పంచస్తవి లఘుస్తవః ఐంద్రస్యేవ సరాసనస్య దదతి మధ్యే లలాటం ప్రభాం సౌక్లీం కాంతుమనుష్ణగోరి ఇవ శిరస్యా తన్వతి సర్వతః ఏషాసౌ త్రిపురా హృది త్యుతిరివోష్ణాంసో సదా హస్తితా చింద్యాన్నః సహసా పదైస్త్రిభిరగుం జ్యోతిర్మయీం వాగ్మయీం యా మాత్రా త్రిపుశీలతా తనులసత్తం తూర్తితి స్పర్ధిని వాగ్బీజే ప్రథమే స్థితా తవ సదాం తాం మన్మహే తే వయం శక్తి కుండలినీతి విశ్వజనన వ్యాపారబద్ధోద్యమా జ్ఞాత్వేతం న పునః స్పృశంతి జననీ గర్భే ఆర్భకత్వం నరాః దృష్ట్వా సంభ్రమకారి వస్తు సహసా ఐతి వ్యాహృతం येनाकूतवसादपीह वरदे बिन्दुं विनाप्यक्षरं तस्यापि ध्रुवमेव देवि तरसा जाते तवानुग्रहे वाचः सूक्तिसुधारसद्रवमुचो निव्यान्ति वक्त्राम्बुजा यन्नित्ये तव कामराजमपरं मन्त्राक्षरं निष्कलम् तत्सारस्वतमित्यवैति विरलः कश्चिद्बुधस्येद्भुवि आख्यानं प्रतिपर्व सत्यतपसो यत्कीर्तयन्तो द्विजा प्रारम्भे प्रणवास्पद प्रणयितां नीत्वोच्चरन्ति स्फुटम् यत्सद्यो वचसां प्रवृत्तिकरणे दृष्टप्रभावाम्बुदैः तातीयं तदहं नमामि मनसा त्वद्बीजमिन्दुप्रभम् अस्त्योर्वोऽपि सरस्वतीमनुगतो जाड्याम्बुविच्चित्तये गोशब्दो गिरिवर्तते सनियतं योगं विना सिद्धिदः एकैकं तव देवि बीजमनघं सव्यं जनाव्यञ्जनम् कूटस्थं यदि वा पृथक्क्रमगतं यद्वा स्थितं व्युत्क्रमा यं यं काममपेक्षयेन विधिना केनापि वा चिन्तितं जप्तं वा सफलीकरोति सततं तं तं समस्तं नृणाम् वामे पुस्तकधारिणीमभयदां साक्षस्रजम् दक्षिणे भक्तेभ्यो वरदानपेसलकरां कर्पूरकुन्दोज्ज्वलां उज्जृम्भाम्बुजपत्रकान्तिनयनस्निग्धप्रभालोकिनीं ये त्वामम्बनशीलयन्ति मनसा तेषां कवित्वं कुतः ये त्वां पाण्डुरपुण्डरीकपटलस्पष्टाभिरामप्रभां सिञ्चन्तीममृतद्रवैरिव शिरो ध्यायन्ति मूर्ध्नि स्थिता अश्रान्ता विकटस्फुटाक्षरपदा निर्यान्ति वक्त्राम्बुजा तेषां भारति भारती सुरसरित्कल्लोललोललोर्मिवत्
ये सिन्दूरपरागपिञ्जपिहितां त्वत्तेजसाद्यामिमाम् उर्वीं चापि विलीनयावकरसप्रस्तारमग्नामिव पश्यन्ति क्षणमप्यनन्यमनसस्तेषामनङ्गज्वरक्लान्त स्रस्तकुरङ्गसावकादृशो यस्या भवन्ति स्फुटम् चञ्चत्काञ्चनकुण्डलाङ्गद धरामाबद्धकाञ्चीस्रजम् ये त्वां चेतसि तद्गते क्षणमपि ध्यायन्ति धृत्वा स्थिरां तेषां देस्मसो विभ्रमादरहरः स्पारी भवन्त्यश्चिरम् माद्यन् कुञ्जरकर्णतालतरला स्थैर्यं भजन्ते श्रियः आर्भट्य शशिखण्डमण्डितजटाजूटाम् नृमुण्डस्रजं बन्दूकप्रसवारिणाम्बरधराम् प्रेतासनाद्यासीनि त्वां ध्यायन्ति चतुर्भुजां त्रिनयनामापीनुतुङ्गस्तनी मध्ये निम्नवलित्रयाङ्किततनुं त्वद्रूपसंवित्तये जातोऽप्यल्पपरिच्छदे क्षितिभुजां सामान्यमात्रे कुले निःशेषावनिचक्रवर्तिपदवीं लब्ध्वा प्रतापोन्नतः यद्विद्याधरवृन्दवन्दितपदः श्रीवत्सराजो भव देवी त्वच्चरणाम्बुजप्रणतिजः सोऽयं प्रसादोदयः चण्डी त्वच्चरणाम्बुजार्चनकृते बिल्वादिलोलुण्ठन सृज्यत्कण्टककोटिभिः परिजयम् येषां न जग्मुः कराः ते दण्डाङ्कुशचक्रचापकुलिशस्त्रीवत्समप्साङ्किकैः जायन्ते पृथिवीभुजः कदमिवाम्भोजप्रभैः पाणिभिः विप्राः क्षोणिभुजो विशस्तदितरे क्षीराजमध्वासवैः त्वां देवी त्रिपुरे परमयीं संतर्प्य पूजाविधौ यां यां प्रार्थयते मनस्थिरधियां तेषां तयेव ध्रुवम् तां तां सिद्धिमवाप्नुवन्ति तरसा विघ्नैरविघ्नीकृता शब्दानां जननी त्वमत्र भुवने वाग्वादिनी चोच्यसे त्वत्तः केशव वासव प्रभृतयोऽप्याविर्भवन्ति स्फुटम् लीयन्ते खलु यत्र कल्पविरमे ब्रह्मादयस्तेऽप्यमी सा त्वं काञ्चिदचिन्त्य रूपमहिमा शक्ति परागीयसे देवानां त्रितयं त्रयीहुतभुजां शक्तित्रयं त्रिस्वरा त्रैलोक्यं त्रिपदी त्रिपुष्करमतो त्रिब्रह्मवर्णास्त्रया यत्किञ्चित् जगति त्रिधा नियमितं वस्तु त्रिवर्गाधिकम् तत्सर्वं त्रिपुरेति नाम भगवत्यन्वेति ते तत्त्वतः लक्ष्मीं राजकुले ययां रणभुवि क्षेमं करीमध्वनि क्रव्यादद्वीपसरुत्पबाधिशबरीं कान्तारदुर्गे गिरौ
भूतप्रेतपिशाचजम्बुकभये स्मृत्वा महाभैरवीं व्यामोहे त्रिपुरां तरन्ति विपदस्तारां च तोयप्लवे माया कुण्डलिनी क्रिया मधुमती काली कलामालिनी मातंगी विजया जया भगवती देवी शिवा जाह्नवी शक्ति शंकर वल्लभा त्रिनयना वाग्वादिनी भैरवी ह्रींकारी त्रिपुरा परा परमयी माता कुमारी चसी आई पल्लवितैः परस्परयुतैर्द्वित्रिक्रमाद्यक्षरैः कार्तैः क्षान्तगतैः स्वरादिभिरतक्षान्तैः शतैः सस्वरैः नामानि त्रिपुरे भवन्ति खलु यान्यत्यन्तगुह्यानि ते तेभ्यो भैरवपत्नी विंशतिसहस्रेभ्यः परेभ्यो नमः बोधव्यानि पुनं बुधैः सुतिर्यं कृत्वा मनस्तद्गतं भारत्यास्त्रिपुरेत्यनन्यमनसा यत्राद्यवृत्ते स्फुटम् एकदवित्रिपदक्रमेण कथितस्तत्पादसङ्ख्याक्षरैः मन्त्रोद्धारविधिर्विशेषसहितः सत्सम्प्रदायान्वितः सावध्यं निरवध्यमस्तु यदि वा किं वा नया चिन्तया नूनं स्तोत्रमिदं पठिष्यति जनो यस्यास्ति भक्तिस्त्वयि संचित्यापि लघुत्वमात्मनि दृढं संजायमानं हठात् त्वद्भक्त्या मुखरीकृतेन रचितं यस्मान् मयापि ध्रुवम् इति श्री कालिदास विरचितं पंचस्तव्यां प्रथमः लघुस्तवः।